उत्तमोऽध्यायः। ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योऽयं युञ्जन्मदाश्रयः असंशयं समग्रम्मा यदा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कच्चिद् यतति सिद्धये यततामपि सिद्धानां कच्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः तं मनो बुद्धिरेव च। अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्तस्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारयत्। अहं कृष्णस्य जगतः प्रभवः प्रलयस्तदा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रजोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो। प्रणव सर्ववेदेषु शब्दः ते पौरुषं ऋषु। पुण्यो दण्डपृथिव्यां च तेजश्चास्मि वावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं तामरादविवर्जितम्। धर्माविरुद्धो भूतेषु तामोऽस्मि भरतर्षभ। ये चैव सात्विका भावः राजसास्तात्मसास्तये। मत्तये वेति तान् विद्धि न त्वं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी एषा गुणमयी मम माया दुरत्यया। मामे मये प्रपद्यन्ते मायामेतां ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः। मायया प्रकृतज्ञाना आसुरं भावमाश्रिताः। चतुर्विध भजन्ते मां जनान् सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्यार्थी ज्ञानी च भरतर्षभ। येषां ज्ञानी नित्ययुक्ता एतद्भक्तिर्विशिष्यते। प्रियो हि ज्ञाति चोच्यते अहं स च मम प्रियः। उदाराः सर्व एवैते ज्ञानित्वात्मैव मे मतम्। अस्थितः संयुक्तात्मा मामेमा उत्तमान्नतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति समहात्मासु दुर्लभः। धामस्तैस्तै श्रुतज्ञाना प्रपद्यन्ते न देवता। तं नियममास्ताय प्रकृत्या नियताः स्वया।
यो यो यां यान्तनुं बद्धः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीह्यते लभते च ततः कामा मयैव विहितान्वितान् अन्तवत्तु बलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योऽधमाया समावृतः मूढोऽयं नाभिजानाति योऽतो मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद ददर्शन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहे